विन्दन्ती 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 सान्ध्यं सान्ध्यं सान्ध्यम् अर्चिः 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 विदलितवपुषः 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 प्रत्यनीकस्य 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 रक्तैः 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 स्फायन् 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 नक्षत्रराशिः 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 दिशि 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 कणशः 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 कीकसैः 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 कीर्यमाणैः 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 नाकौकः पक्ष्मलाक्षी नाकौख पक्ष्मलाक्षी नाकौख पक्ष्मलाक्षी नवमद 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 हसित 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 छायया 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 चन्द्रपादान् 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 राथाङ्गी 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 विस्तृणाना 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 रचयतु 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 कुशलं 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 पिण्डिका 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 यामिनीवः यामिनी वः यामिनी वः विन्दन्ती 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 सान्ध्यमर्चिः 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 विदलितवपुषः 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 प्रत्यनीकस्य रक्तैः प्रत्यनीकस्य रक्तैः प्रत्यनीकस्य रक्तैः स्फायन्नक्षत्रराशिः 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 दिशि दिशि कणशः दिशि दिशि कणशः दिशि दिशि कणशः कीकसैः कीर्यमाणैः कीकसैः कीर्यमाणैः कीकसैः कीर्यमाणैः नाकौकः पक्ष्मलाक्षी नाकौक पक्ष्मलाक्षी नाकौक पक्ष्मलाक्षी नवमद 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 हसितच्छायया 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 चन्द्रपादान् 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 राथाङ्गी विस्तृणाना राथाङ्गी विस्तृणाना राथाङ्गी विस्तृणाना रचयतु कुशलं रचयतु कुशलं रचयतु कुशलं पिण्डिकायामिनीवः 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 विन्दन्ती सान्ध्यमर्चिर्विदलितवपुषः प्रत्यनीकस्य रक्तैः विन्दन्ती सान्ध्यमर्चिर्विदलितवपुषः प्रत्यनीकस्य रक्तैः विन्दन्ती सान्ध्यमर्चिर्विदलितवपुषः प्रत्यनीकस्य रक्तैः स्फायन्नक्षत्रराशिः दिशि दिशि कणशः कीकसैः कीर्यमाणैः स्फायन्नक्षत्रराशिः
दिशि दिशि कणशः कीकसैकीर्यमाणैः स्फायन्नक्षत्रराशिः दिशि दिशि कणशः कीकसैकीर्यमाणैः नाकौकः पक्ष्मलाक्षी नवमदहसितच्छायया चन्द्रपादान् नाकौकपक्ष्मलाक्षी नवमदहसितच्छाययच्चन्द्रपादान् नाकौकपक्ष्मलाक्षी नवमदहसितच्छाययच्चन्द्रपादान् राथाङ्गी विस्तृणाना रचयतु कुशलं पिण्डिकायामिनीवः राथाङ्गी विस्तृणाना रचयतु कुशलं पिण्डिकायामिनीवः राथाङ्गी विस्तृणाना रचयतु कुशलं पिण्डिकायामिनीवः विन्दन्ती सान्ध्यमर्चिर्विदलितवपुषः प्रत्यनीकस्य रक्तैः स्फायन्नक्षत्रराशिः दिशि दिशि कणशः कीकसैः कीर्यमाणैः नाकौकः पक्ष्मलाक्षी नवमदहसितच्छायया चन्द्रपादान् राथाङ्गी विस्तृणाना रचयतु कुशलं पिण्डिकायामिनीवः।